श्री श्रीगुरुभ्यो नमः हरिः ॐ श्रीपरमगुरुभ्यो नमः हरिः ॐ श्रीमदानन्दतीर्थभगवत्पादाचार्येभ्यो नमः हरि ओं अथ श्री श्रीविजयीन्द्रस्तोत्रं श्री श्रीमध्वजयराजेन्द्रविबुधेन्द्रार्यवंशजं सुरेन्द्रकरसञ्जातं विजयीन्द्रगुरुं भजे नये शब्दमये पूर्वनये वेदशिरश्चये न्याये च चतुरध्याये धिये काव्यविशुद्धये षड्वारं व्यासराजेन्दुमुखात् श्रुत्वा विशेषतः मध्वशास्त्रार्थसारं तु व्याचक्षाणं निजान् प्रति नवकृत्वोऽन्यायसुधां व्यासतीर्थपयोनिधेः उद्धृत्य पीतवन्तं च न कीन्द्रमिव सन्नुतं खगेन्द्रस्कन्धमारूढम् उपगूढं स्वजायया गाढं नारायणं प्रौढं भजमानं दृढं सदा श्रीरामं हनुमत्कामं कामकोटिमनोरमम् सव्यासं रक्षसां भीरुं सेवमानं रघुत्तमम् उपस्य नारसिंहं च सुपापीकृतपीडनम् अपस्य दूरतो धीरम् अपारमहिमाकरं जयप्रदं मन्त्रजातं जपन्तं जय जपताम्बरं जगन्नाथं जगत्यां च निगदन्तं जगद्गुरुम् जितषड्वैरीं न मोद कारिणं दोषहारिणं कारणं सर्वविद्यानां शरणं चरणं जुषां सदयं धीमयं ध्येयं सुखोपायं विनिर्भयं पूतकायं गतापायं न जेयं विगतामयम् जित्वा वादेवीरशैव गुरुं विस्तृतसन्मठम् अपहृत्येहसंवासं कृतवन्तं सतां हितं दुर्वद्यपेयरचितग्रन्थारण्यविनष्टये चतुस्सङ्ख्यादिकसत ग्रन्थ अग्नीनां प्रचोदकं चतुष्षष्टिकला विद्या पूर्णोऽयमिति बन्धिभिः राजमार्गे घोष्यमाणं श्रीमद्धमतवर्धनं सुन्दरे कुम्भकोणाख्ये पुरे मन्दरसन्निभे वृन्दावने राजमानं सेवकानां सुरद्रुमं समुद्रं चोर्ध्वपुण्ड्राङ्कं समुद्रं सुगुणैरलं सुभद्रं वचसा नित्यं विनिद्रं विकसन्मुखं वातातपादिजं दुःखं दिक्कुर्वन्तं धियाधिकं तपन्तं मनसां मुख्यं कुर्वन्तं सुधियां सुखं यद्वृन्दावनमृत्तीर्थपानं पापविमोचनं नयनं पुण्यराशीनाम् अवनं सम्पदं च तम् सेवके सेवकेष्ट सुवर्षिणः प्रपद्ये राघवेन्द्र्य गुरोरपि परं गुरुं विजयीन्द्रगुरुस्तोत्रं तद्भक्तेन कृतं हृदा यः पठेत् स भयान्मुक्तः सर्वत्र विजयी भवेत् वचश्रीतुलसीमाला सेतुमाधवनिर्मिता गुरुणा विजयीन्द्रेण ध्रियतां सघृणे हृदि इति श्रीलक्ष्मीनरसिंहसुतसेतुमाधवसूरीविरचितं श्रीविजयीन्द्रस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु